પૂજમાં આવી જાય આ બધા આવી જાય. શૈલેષભાઈ પેલો આવી જાય. આવી જાય બધા. બેટા પાડ લેજે ફોટા આપણા ફોનમાં. રુદ્ર મહાયાગ તથા સહસ્ત્રચંડી મહાયાગ હોમાત્મક યજન તારીખ 22 ડિસેમ્બર 2024થી શરૂ કરી અને 28 ડિસેમ્બર 2024 સુધીમાં 145 બ્રાહ્મણો દ્વારા નવા પીપોદરાના શ્રી અમૂલ ફેડરેશન આણંદ તથા સાબરડેરી ચેરમેન સાહેબ શ્રી શામળભાઈ બાલાભાઈ પટેલ પરિવારના આંગણે 145 વિદ્વાન ઋષિકુમારો ગુજરાત, રાજસ્થાન, સૌરાષ્ટ્રથી પધારેલા વિદ્વાન બ્રાહ્મણોના સાનિધ્યમાં શ્રી શાસ્ત્રી જલેશભાઈ ભટ્ટ એટલે કે મારા દ્વારા આ સંપૂર્ણ હોમાત્મક યજનનું આયોજન પીપોદરાના આંગણે થઈ રહ્યું છે. અને સંપૂર્ણ યજ્ઞની અંદર આ યજ્ઞશાળાનું જે નિર્માણ છે એ દેશી ગાયના છાણ ઝરણમાંથી નિર્માણ કરવામાં આવ્યું છે. સંપૂર્ણ વૈદિક પ્રાચીન પરંપરાના અનુસાર યજ્ઞશાળા વાંસમાંથી બનાવવામાં આવી છે. મંડપ રચના સાથે સાથે યજ્ઞમાં કાળા તલ, દેશી ગાયના ઘી વગેરેની જે આહુતિ છે, જે 24 લાખથી પણ ઉપર આપવામાં આવી રહી છે. આ યજ્ઞની પૂર્ણાહુતિ 28/12/2024ના દિવસે છે. એકંદરે આ યજ્ઞના દર્શનનો લાભ અવશ્ય લેવો જોઈએ, કારણ કે ગુજરાત પ્રાંતની અંદર સૌ પ્રથમવાર શિવ અને શક્તિનો આ મહાયાગ પીપોદરાના આંગણે થવા જઈ રહ્યો છે. હું સાહેબશ્રીને વિનંતી કરી પીપોદરા ગામે અતિ મહારુદ્ર અને સહસ્ત્ર ચંડી યાગનું 22મીથી આયોજન કરવામાં આવ્યું છે. આ યજ્ઞની અંદર દેશી ગાયનું છાણમૂત્રથી યજ્ઞ મંડપ તૈયાર કરવામાં આવ્યો છે. વાંસના ઉપયોગથી પણ યજ્ઞ મંડપ તૈયાર કરવામાં આવ્યો છે. આ મંડપની અંદર 145 ઋષિકુમારો હાજર છે અને એમના વૈદિક મંત્રોચ્ચારથી યજ્ઞનું આયોજન કરવામાં આવ્યું છે. આજે પણ આપણી પરંપરાના આધારે ગૌપૂજનનું પણ આયોજન કરેલું છે. ગૌ માતાને આપણે યાદ કરી અને એનું પૂજન પણ કરવાના છીએ. તો આ રીતે યજ્ઞનું દર્શનનો લાભ લેવા માટે 28મી સુધી આવવા માટે મારું હાર્દિક આમંત્રણ છે. ॐ भुवं भुवः, ॐ स्वः। નમો. ब्राह्मणेय स्वाहा। ओम नमः श्रुताय श्रुतसेनाय स्वाहा। ओम नमः दुर्गाय अन्याय स्वाहा। ओम नमः दृष्टवेद पुरुषाय स्वाहा। ओम नमः निखंडे गुरुमणे स्वाहा। ओम नमः तीक्ष्णे कविताय जने स्वाहा। ओम नमः स्वाय जने। ओम नमः सूर्याय सत्याय स्वाहा। ओम नमः गत्याय नित्याय। ओम नमः पुण्य। ओम नमः सोमाय रुद्राय स्वाहा। नमः स्तोत्राय अरुणाय ओम नमः शक्तिपते स्वाहा। ओम गुराय भीमाय ओम नमः प्रेमदाय वीराय स्वाहा। ओम नमः हंद्रे जानीय। ओम नमः उच्चभ्य स्वाहा। ओम नमस्ताराय स्वाहा। सुंदरम स्वाहा। ओम दाताय शिवातनो शिवा शिवा वेगरि शिवार्थे गिरिजयनमणि जीवते स्वाहा। परिणवदशे तिरुवनन्तपुरते धर्मत्रिकायोपस्थितं मध्वत्य तलुक्य विद्वत्सुखातन्यामित स्वाहा। ओम स्वाहा। स्वाहा। ओम सहस्राणि सहस्रवा महादेव वाजिदेका पुरस्वजनिमत्र महानिर्मसे स्वाहा। स्वाहा। ओम नीलग्रीवाः श्रीकण्ठा सभा अदक्षमातरा शिखाशाकप्रतिनादेका पुरस्वजनिमत्र महानिर्मसे स्वाहा। ओम ज एतावन्तस्य भूया कुशस्थो दिशोर्द्रा। समृद्धि नमोऽस्तु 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 जां दिग्मोश्चनो द्विजमेकं जम्भे नमः स्वाहा। ओम भो ओम भव ओम स्वाहा। ओम भो ओम भव ओम स्वाहा। ओम नमस्ते रुद्रमन्यवतो देवं गिरिजन्तास्ते विपर्कच्छ वै शिवां गिरिदतां कर्माय कुचि प्रभं जगदा स्वाहा। ओम शिवे नमः सर्वाग्रियच्छा। स्वाहा। ओम असो साम्रो अरुण उदपुर मंगलादे। स्वाहा। नमस्तो नीलग्रीवाय रत्नाक्षामिडुगे दोजे सद्वानदभ्यो करणमः स्वाहा। ओम मानसो देवानगोकुमारसे मुरीगमान वीरान द्रवाम्नव धीरविकन्य ओम नमो वृक्षभ्यो हरिकेशभ्यः पशूनां पतये नमः स्वाहा। ओम नमो हरिकेशाय पतये नमः पतये नमः स्वाहा। ओम नमः सूताय देवदानं पतये नमः स्वाहा। स्वाहा। नमो भोदेवाय विष्णुपतिनां पतये नमः स्वाहा। नमः स्वाहा। नमो पतये नमः स्वाहा। स्वाहा। ओम नमो निचेनवे परिचरण्यं पतये नमः स्वाहा। नमः ओम नमः ईगोवद्भ्यो धन्वाय विषवो नमः स्वाहा। स्वाहा। ओम नमः तिष्ठभ्यो दावद्भ्यो नमः स्वाहा। ओम नमः स्वभ्यो शपद्भ्यो। ओम नमो व्रातभ्यो व्रातपतिभ्यो नमः स्वाहा।